अतुलशरभो भीमस् अतुलशरभो भीमस् समयज्ञो हविर्हरिः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः लक्ष्मीवान् समितिञ्जयः अतुलशरभो भीमस् समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः हेतुर्दामोदरः सहः महीधरो महाभागो महीधरो महाभागो वेगवानमिताशनः वेगवानमिताशनः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवश् उद्भवः क्षोभणो देवश् श्रीगर्भः परमेश्वरः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता करणं कारणं कर्ता विकर्ता गहनो गुहः विकर्ता गहनो गुहः उद्भवः क्षोभणो देवश् श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः अतुलशरभो भीमस् समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवश् श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः